वामदेवाय नमः इति स्नानम् शंभवे नमः। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्नवभूतो धैषवे नमः। नमस्ते अस्तु तन्मने बाहुभ्यामुदते नमः। यादेशाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च वशवतये च नमः उग्राय च भीमाय च नमो वदाय च दूरे वदाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। शंभवे समयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीत्याय च कूल्याय च नमः पाद्याय च वाद्याय च नमः प्रधरणाय च उत्तरराय च नमः कार्याय च आराध्याय च नमः शक्त्याय च भेन्याय च नमः सिगात्याय च प्रवाह्याय च कामस्य मे सोमनसस्य मे भद्रं च मे श्रेयश्च मे वशश्च मे यशश्च मे मृगश्च मे द्रविणं च मे यन्त्राच मे मे क्षेमश्च मे दृशश्च मे विश्वञ्च मे महश्च मे शुम्भिश्च मे ज्ञातं च मे सूश्च मे सीरं च मे लयं च मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातश्च मे दीर्घायत्वं च मे नित्यं च मे महिं च मे शुगं च मे शयनं च मे शुषा च मे शिथिलं च मे सत्योजाताय वे नमो नमः। भवे भवे नादि भवे भवस्वमान् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो करणाय नमो फलाय नमो फलप्रमदनाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा मे अस्तु सदाशिवो। ज्येष्ठाय नमः वस्त्रं समर्पयामि। श्रेष्ठाय नमः उपवीतं समर्पयामि। कालाय नमः दिव्यपरिमल श्रीगन्धान् धारयामि। फलविकरणाय नमः इति अक्षतानि समर्पयामि। ओम भवाय देवाय नमः।